ओम भोः ओम भोवं सुभावं महावं जनावं तपावं सत्यं तच्चव तुर्वरेण्य भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतं ब्रह्म पूर्ववस्सुवरोः ममो भक्तः समस्ताद्वरितच्छद्वारः श्रीः परमेश्वरः श्री दत्तात्रेय प्रीत्यर्थं शुभे शोभने मुहूर्त्याद्य ब्रह्मणः द्वितीयवराहे श्वेतवराह कल्पे वैवस्वता मन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भारतवर्षे भरतखण्डे शताब्दे मेरोः दक्षिणे पार्श्वे अस्मिन्ने वर्तमानेन व्यवहारिका चौद्रचान्द्रमानेन प्रभवादीनां दष्ट्याः संवत्सराणां मध्ये श्रीमङ्गलकराः विश्वावसु नाम संवत्सरे दक्षिणायने वर्षऋतोः भाद्रपदमासे कृष्णपक्षे पंचम्यासुवितो वासरः वासरस्तु भृगवासरयुक्तायाम् अश्विनी नक्षत्रयुक्तायां शुभनक्षत्रा शुभयोगा शुभकरणा एवं गणा विशेषणा विदिष्टायाम् अस्यायां शुभदितोः अस्याः देवदेवस्याः यजमान्यस्याः संकल्पविधानेन अद्य करिष्ये अस्याः यजमान्यायाः समुक्तेन अस्याः आत्योन्नाम्याः महका नक्षत्रे सिंहराशो जातायाः मैकेल् नाम्याः युजेनियानाम्याः अस्य यजमान्यायाः सह कुटुम्बस्य क्षेमस्थैर्य वीर्य विजयः अभय आयुः आरोग्य ऐश्वर्याणाभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधाः फलपुरुषार्थाः सिद्ध्यर्थम् इष्टकाम्यार्थाः भूयाः फलपुरुषार्थसिद्ध्यर्थं सत्सन्तानसौभाग्याः भूयाः फलपुरुषार्थ सिद्ध्यर्थं गुरु सद्दत्तात्रेय स्वामी देवता अनुग्रह परिपूर्ण अनुग्रहेषु तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो दत्तात्रेय प्रचोदयात्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरुसाक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम श्री गुरु दत्तात्रेय स्वामी देवतायै नमः। अस्य यजमान्यायाः दिव्य भौमान्तरिक्ष उत्पात दुष्यकुण दुष्स्वप्न निवर्तमरे करिष्माण मंत्र यंत्र तंत्र उपचार विचचूर्ण प्रयोग करना वशीकरण मोगन स्तंभन उच्चाटन मारण बंधन आदि सज्जनितोपद्रव निवारणार्थेन सूर्य चंद्र कुजा बुधु गुरु शुक्र शनि राहु केतु चारवसात् जनित सकल दोष निवारणार्थेन इंद्र अग्नि यम नैऋति वरुण वायु कुबेर ईशान्याष्टदिक्पालक देवतानुग्रहेण अस्य यजमान्यायाः जन्म रासवसात् नाम रासवसात् जन्म नक्षत्रवसात् नाम नक्षत्रवसात् जन्मांशवसात् नामांशवसात् विविध भेदवसात् कालचक्रवसात् भावग्रहवसात् जनिता सकल दोष परिहारार्थेन अस्याः ज्ञानतः अज्ञानतः कृतः भगवत् भागवत अपचारादि समस्त दोष निवारणार्थेन श्री गुरु दत्तात्रेय स्वामी देवताः अभिषेकानन्तरं करिष्ये। हरि ओम गुरु दत्तात्रेय स्वामी देवताभ्यो नमः। गणानां गणपतिं भवामहे कविं कवीनापमस्रवस्रवा ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नो दिवेधीदसादन श्रीमहागणाधिपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। गजाननं भूतगणाधिसेवितं कवितशम्भुकवितारपश्यतम् उमासुतं शोकविनाशकार नमामि विघ्नेश्वरः पादपङ्कजम् अगजानन पद्मार्गं गजानन महर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। नमस्ते रुद्रमन्यभवतोत निसवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां ते नमः। यातयस्य मतमा शिवं भवोभते धनुः शिवा सरव्याय तपतयानो रुद्रमुनयाः याते रुद्रशिवाः तनुघोरा पापकाशिनीः
तयाणस्तनवसन्त मया गिरिसन्त विशाखसीः यामिशं गिरिसन्त हस्ते रिभिर्षस्तवे शिवां गिरितत्रां कुर्माकुं पुरुषं जगते शिवे नमससा त्वा गिरिसाक्ष यदामसीः स यदा नः सर्वमिज्जगत् सुमना अचते अध्वमोक्षाधतभक्ताः दैवोऽभिषके अहेकं च सर्वान् च यातु धान्यः असव्योस्ताम्रो अरुण उत बभ्रोक्षमङ्गलः ये चैमागं हृत्रो अभितो दिक्षुः असव्यो वसस्वति नीलग्रीव हिलोहितः उतैनं गोपा अदृशन् दृशन्नदार्यः नमस्ते अस्तु नीलग्रीवाय सहस्राक्षाय मेडुषे अधो ये अस्य सत्तानो हन्तेभ्यो करन्नमः प्रमुञ्चदन्मरप्योज्यां योज्यां याच्छते अस्य विषवः परातो भगवो अवस्तं धनस्तुगं सहस्राक्षसदेशुदेः निशीर्य शिल्यानामुकाशिवो नः सुमना भव विद्यं धनुःकवर्दिनो विशल्यो भानुवाकुम्बुत मनीषन्नश्रेषभ आभुरस्य निसङ्गितिः एते भेदुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतः यक्ष्मया परिभुजा नमस्ते अस्तायुधाय ननातताय दुष्टवे उपाभ्यामुत ते नमो बाहुभ्यातव धन्वने परिते धन्वनो हेतिः वर्णद्भ्या ईश्वतः अदो ये दुस्तभारे अस्मिन् देहितम् नमः शिवायै नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्नि कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमस्ते नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो अरिकेशेभ्यः पशूनां पतये नमो नमो नमः स्विञ्जराय तुसीमते पतीनां पतये नमो नमो भब्लुसाय निव्यादिने अन्नानां पतये नमो नमो हरिकेशाय उपभीतिने पुष्ठानां पतये नमो नमो नमः भवस्य हेत्यां जगतां पतये नमो नमो रुद्राय तावितात्मने क्षेत्राणां पतये नमो नमः नमः सुतायाः वन्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे भानिजाय कक्षाणां पतये नमो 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 भवन्तये वारुवस्त्रदाः औषधीनां पतये नमो नमो उच्चैरोषाय क्रन्धयते पतीनां पतये नमो नमो कृक्षवीताय धावते सत्त्वानां पतये नमो नमो नमः सहमानाय निव्याधिने अभ्याधनीनां पतये नमो नमो ककुभाय निसङ्घिने निसङ्घिने निषुदमते सत्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायोनां पतये नमो नमो निषेरय परशराय आरण्याणां
पतये नमो नमो श्रिकायभ्यो श्रिकागम्भ्यभ्यो मुष्टतां पतये नमो नमो नित्येचने नक्रधाय प्रकृतानः पतये नमो नमः नमो उष्णेशने गिरिजराय कुलुञ्जानापतये नमो नमो यस्मद्भ्यो धन्वाहृद्भ्यक्षभो नमो नमो आतन्वाने प्रतिदानेभ्यक्षभो नमो नमो आयुभ्यक्षो विभ्रुभ्यक्षभो नमो नमो अपभ्यो विभ्रुभ्यक्षभो नमो नमो अश्विनेभ्यक्षयाभ्यक्षभो नमो नमो सभाभ्यक्षाकुभ्यक्षभो नमो नमो तिष्ठभ्यो धावभ्यक्षभो नमो नमो सभाभ्यः प्रतिसभाभ्यक्षभो नमो नमो अश्वेभ्यो अश्वपदेभ्यक्षभो नमो नमः नव अव्ययाधिनीभ्यो वदञ्जीभ्यक्षभो नमो नमो रुग्नेभ्यो वृक्षपदेभ्यक्षभो नमो नमो भ्रातेभ्यो भ्रातपदेभ्यक्षभो नमो नमो घनेभ्यो घनिपदेभ्यक्षभो नमो नमो विरूपेभ्यो विश्वरूपेभ्यक्षभो नमो नमो महभ्यस्वल्लकेभ्यक्षभो नमो नमो रथेभ्यो व्रतपदेभ्यक्षभो नमो नमो राधेभ्यो व्रातपदेभ्यक्षभो नमो नमो चैनाभ्यक्षभो नमो नमो छत्रभ्यो चन्द्रहिभ्यक्षभो नमो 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 कुलालेभ्यः कर्मभ्यक्षभो नमो नमो भुञ्जिष्ठेभ्यो निषाधेभ्यक्षभो नमो नमो विश्वभ्यो धन्वाहृभ्यक्षभो नमो नमो युगनभ्यक्सन्द्रहिभ्यक्षभो नमो नमो सभाभ्यां प्रतिसभाभ्यक्षभो नमो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहमानाय सततन्वने च नमो गिरिजाय च देभीष्टाय च नमो मेदुष्टमाय च चेतमने च नमो अस्त्राय च वामनाय च नमो बृहती च भक्तीय च नमो भृत्थाय संवृद्धने च नमो अग्र्याय च प्रथमाय च नमो आचभे च अजराय च नमो सेभ्याय च चेभ्याय च नमो वृद्धाय संवृद्धने च नमो अग्र्याय च आचभे च अजराय च नमो सेभ्याय च चेभ्याय च नमो भोध्याय च वात्सुन्याय च नमो श्रोप्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो भोर्वजाय च जबरजाय च नमो मध्यमाय च चाभल्याय च नमो जगन्याय च बुद्ध्यमाय च नमो सोमाय च प्रसव्याय च नमो याम्याय च क्षेम्याय च नमो वोध्याय च कल्याय च नमो श्लोक्याय च भट्टाय च श्रवाय च खच्चाय च श्रवाय च प्रतसवाय च नमः आशुषेनाय दाशुरदाय च नोमाशूराय च अभिनन्ददे च नमो आशोवच्यवर्मणे च भरोदने च नमो बिल्वने च कवचने च नमः श्रुताय च श्रुतचैनाय च नमो दुन्दुभ्याय च हन्याय च नमः दुष्टवे च प्रहिताय च नमः धूताय च प्रहिताय च नमः निशङ्कने च जपदे च नमः श्रीत्यायतने सुतायते च नमः स्वधाय च सुतधन्वने च नमः सुध्याय च पद्याय च नमः काभ्याय च नीभ्याय च नमः सोऽध्याय च सरस्याय च नमः नाध्याय च वैचञ्चाय च नमः गोभ्याय च साभच्चाय च नमः भच्चाय च साभच्चाय च नमो मेघ्याय च विद्भ्याय च नमः आश्राय च वात्साय च रेश्मयाय च नमः वास्तव्याय च वास्तुवाय च
नमो सोमाय च रुद्राय च नमस्ताम्भ्राय च अरुणाय च नमः शङ्खवेश भवो भवेश नमः उग्राय च भीमाय च नमः अग्रे भदाय च दूरे भदाय च नमः अन्त्रे अहनीयते च नमः रक्षेभ्यो अरिकेशेभ्यः नमस्ताराय नमः सम्भवे च नमो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः श्रीत्याय च कोल्याय च वाध्याय च वाध्याय च पतरणाय च सोतरणाय च नमः आचार्याय च शालाध्याय च नमः सेत्याय च ध्याय च नमः सहेत्याय च प्रहेत्याय च नमः हिरण्याय च प्रबध्याय च नमः किञ्चैलाय च चयनाय च नमः खबर्धिने च बलस्तये च नमः घोष्ठाय च गुह्याय च नमः स्थालाय च गह्चेत्याय च नमः काट्याय च गह्चेत्याय च नमः हृदयाय च सन्धेत्याय च नमः पाहुंसत्याय च रजस्याय च नमः शूराय च हरित्याय च नमः लोप्याय च सोलाप्याय च नमः ओष्म्याय च सोऽप्याय च नमः पर्णाय च पर्णसध्याय च नमः अपरगुणमायाय च विज्ञते च नमः अकिरकेभ्यो वकिरकेभ्यो नमः अकिरकेभ्यो देवानां हृदयेभ्यो नमो विच्छिन्नकेभ्यो नमः आवेर्नकेभ्यो देवानां हृदयेभ्यः त्रापे अन्धदस्पतिं धरित्रं नीललोहितां येषां पुरुषाणां येषां पशूनां माभिर्मोर्होमो येषां किञ्चना भवतु ॐ किञ्चना भवतु येषां पुरुषाणां येषां पशूनां भाविर्मोर्होमो येषां किञ्चना भवतु याते रुद्रा तपसे कवर्धिने च यद्वीराय प्रमराभहेममिं यदा हस्तरसचतुष्पथे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं भृणानो रुद्रभावितो ह्यदेस्वमस्मिन्नमतामधेमते याक्षयो भरतपतरप्रुद्रप्रणीतोः मानो महान्तभतमानो अत्मकं मानो भच्छन्तभतमानः भक्षतं मानो पितरं पितरं होतमातरं प्रियं मानो रुद्ररीरसः मानस्तोके मान आयुषे मानो घोषो मानो अश्वेशरीरिषः वीरान् मानो रुद्रभावितो वदीतमस्मिन्नमसामधेमति आरात्रे भोग्नं हुतपूरशग्नि यद्वीराय व्रतारक्षासना भृत्ययाः गोरुद्रप्रणीतोः मृडानो रुद्रे रुद्रस्तभानो अन्विन्त अस्मिन्नमसन्तधेमाः परिणो रुद्रः एतिः वृणद्भा दुर्मित्रगायोः अवस्थिरा अवसर्गं लीनाः मे दुष्टमसि पतमासि वो न समना भव परमे वृक्ष आयदं हृदाय कृतकं भसान आचरणाकं विप्रदाहि उग्र विप्रदाहिः विकिरददा नीललोहिता नमस्ते अस्तु भगवः नमस्ते सहस्रादिहेदि भूम्या सहस्रादि सहस्रदा हे रुद्रादि भूम्यां ते साहं सहस्रयो ये सा ईशान भगवो परासीमकाकृतिः ये सहस्राणि सहस्रदा हे रुद्रादिभूम्यां ते साकं सहस्रयोजने अवधन्वानि धन्वसीः ये नीलग्रीवासितिघण्टा सर्वादक्षमासराः नीलग्रीवासितिघण्टाधिवगं रुद्रा उपसृताः ये वृक्षेभ्योऽसस्मिञ्जरा नीलग्रीभो इरोहितः ये भूतानि मधिपतयो विषकापिकवर्तिनः ये अन्येषु विवदन्ति पात्रेषु पिबजो जनाः ये पदा मैलभूता इवद्वितः ये तीर्थानि प्रचरन्ति विभ्यो निषिङ्गिनः तेषां भूया ये रुद्र विविरितरेः ते साहं सहस्रयोजने अवधन्वानि धन्वसीः नमो रुद्रो ये पृथिव्यै हे अन्तरिक्षे हे दिवि
येषामन्नं वातो वर्षं दश प्राशी दश दक्षिण दश उदीचेतेयं विष्णोस्मनो वेष्टि संवेदं वेददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारिकमेव बन्धनामुख्यो मृत्युयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारिकमेव बन्धनात् मुक्त्योर्मुक्षीयमामृतात् ॐ शान्ति शान्ति शान्तिः ओम गुरु दत्तात्रेयामूर्तये स्तोत्र महामन्त्रस्याः अस्याः शिवानुजष्टाः ओम बहुदैत्यविनाशकारं भगवतं बहुकालवत्यं बलबुद्धिं शोकविद्य गुरुमूर्तिं तत्रये परंपरा पुरुषोत्तम पाशुपाशहरं परमैत्रशोत्तराः ऋतुतो हि नित्यं बलधं बलधं भजन्तं तु ऋतं गुरुमूर्तिमहं प्रपद्ये। ओम श्री गुरु दत्तात्रेय स्वामी देवतायै नमः। ओम सहस्रशीरुषा वृषः सहस्राक्ष सहस्रवात् स भूमिन् ईश्वतो भृत्वा अत्यधिष्ठत्दशाङ्गुलं पुरुषभे वेदकं सर्वं यद्भूतं यक्षभव्यं मृतामृतस्य श्रेषानः यतन्वेनातुरोहदेः एताभानस्य महिमाः अदोऽध्याया गच्छ पुरुषः पादोः शेषा भवात्मनः ततो विश्यं यक्रामतेः शासनाम सबे अदेः तस्मात् हृदया इदाय चाह तस्मादस्व अजायन्तेः एकेशो भयाभिहितः गावो न दक्षरे तस्मात् यदो तस्माजावयः यत्पुरुषं यददोः मृदकापकल्पयन् यस्य कौ बाहोः काभोरुपादामुक्षैतेः ब्राह्मणो मुखमासीः बाहुराजन्यः कृतः भूरुरयदद्भैषः भद्रां शूद्रो अजायताः ब्रह्मचन्द्रमा मनसो जातः तच्चूर्यो अजायताः मुखाहिन्द्रच्चाग्निच्चाः प्राणाद्वायुरजायताः नाभ्या आसन्तरिक्षं श्रेक्षौसौ समवर्तताः अध्यां भूमि सदस्रोत्रात् अदालोकाहम् अकल्पयन् वेदाः वेदं पुरुषं महान्ताम् आदित्यवर्णं समदस्तु भारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा अभिधं ददास्ते दाता पुरस्ताद्यमुराजहार तशक्रप्रविद्भां प्रथितिस्रतिस्रः तमेवं हित्वानमृतः इह भवति नान्यपन्ताः विद्यते ह्यनायाः प्रजापतिश्च गर्भे अन्तः अजायमानो बहुधा जजायते तस्य धीराः परिमानन्तयोनिं मरीचीमामदरक्षन्तु वेदसः
यो देवेभ्यो भ्रातपति यो देवानां पुरोहितः पूर्वो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे वृचं ब्राह्मं जनयन्तः देवा अग्रे द्रवद्रवन् यस्मै वोः ब्राह्मणो विद्यात् तस्य देवाः असन्वते वीक्षते कलक्ष्मी च पत्योः अहोरात्रे पाक्वेः नक्षत्राणि रूपम् अश्विनौ व्याप्तं इष्टं मनीषाना अमं मनीषाना सर्वं मनीषाना ॐ शान्ति शान्ति शान्तिः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। आवदाभन्त भक्तारं धातारं सर्वसंपदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ओम श्रीपादवल्लभा गुरुवो वन्दिरविधानाः वैराग्याः वैराग्यदीप्तः परमयोज्ज्वलमूर्तिः परम्पराः संभराः तत्वैर नमो नमः। श्रीपादवल्लभो गुरु करकल्पवृक्षेः भक्तिनिधाय वृश्चिकं सम्प्रदं राज्यं चिदम्बरं श्री सुकृतं श्री दत्त गुरुदत्तात्रेय स्वामी देवतायै नमः। श्रीपादवल्लभ गुरोः परमेश्वरस्य योगीश्वरस्य शिवशक्ति समन्वयं श्रीपार्वतस्य शिखरं शूलसन्निधं त्रैलोक्यनाथं समवानमामि। श्री गुरुदत्तात्रेय स्वामी देवतायै नमः। ओम श्री गुरुदत्तात्रेय देवतायै नमः। दत्तात्रेय नमः देवदत्तात्रेय नमः ब्रह्मदत्तात्रेय नमः विष्णुदत्तात्रेय नमः शिवदत्तात्रेय नमः अत्रिदत्तात्रेय नमः आत्रेयाय नमः अत्रिवरदायै नमः अन्मायै नमः अनुसमायै नमः वरदायै नमः अवधूतायै नमः धर्मायै नमः धर्मपरायणायै नमः धर्मपतिहे नमः सिद्धायै नमः सिद्धिदायै नमः सिद्धिपतये नमः सिद्धिसेवितायै नमः गुरवे नमः गुरुगंगायै नमः गुरुभ्ये नमः गृष्ठायै नमः वरिष्ठायै नमः महिष्ठायै नमः मैत्रिणी नमः योगायै नमः योगमायै नमः योगेश्वरायै नमः योगपतये नमः योगिनी नमः योगदिशायै नमः योगपरायणायै नमः योगेन्द्रायै नमः दिगंबरायै नमः दिव्यांबरायै नमः पीतांबरायै नमः श्वेतांबरायै नमः चित्रभायै नमः फलायै नमः कुमारायै नमः किशोरायै नमः कंदर्भायै नमः कमलायै नमः सुरगायै नमः विरायै नमः विरंदितायै नमः अमृतवर्षिणी नमः उग्रायै नमः विष्टायै नमः श्रेष्ठायै नमः शांतायै नमः अघोरायै नमः गुडायै नमः गुडायै नमः अनेकात्मने नमः दिव्यनेत्रायै नमः त्रिनेत्रणी नमः विभुजायै नमः मृडायै नमः अच्छमाल्यायै नमः कमंडलायै नमः शूलान्यै नमः डमरकधारिण्यै नमः शंकरण्यै नमः गदिनी नमः मुनये नमः मौनये नमः विरूपाये नमः स्वरूपाये नमः सहस्रशिखरे नमः
सहस्राक्षायै नमः सहस्रभाविने नमः सहस्रयुधायै नमः सहस्रपादायै नमः सहस्रपद्ममालायै नमः पद्महस्तायै नमः पद्मपदायै नमः पद्मनाभायै नमः पद्ममालिकायै नमः पद्मगन्धर्वजायै नमः पद्मिनी किङ्किरेणे नमः ज्ञानिनी नमः ज्ञानगम्यायै नमः ज्ञानविज्ञानमूर्तये नमः दीनिनी नमः धनिष्ठायै नमः दूलदुमरदायै नमः चण्डमालिन्यै नमः दिव्यगन्धर्वमालिनी नमः प्रयुक्तायै नमः प्रमक्तायै नमः प्रकृविष्टप्रदायै नमः वैष्ठस्वरूपप्रदायै नमः वरदायै नमः वरिणी नमः ब्रह्मिणी नमः ब्रह्मरूपायै नमः विष्णवे नमः विष्णुरूपिणी नमः शङ्करायै नमः आत्मनि नमः अनन्तात्मनि नमः परमात्मनि नमः गुरुदत्तात्रेय स्वामिदे नमः। नानाविध परिमल मंत्र पुष्पमालिकां समर्पयामि। ओम तत्पुरुषाय विद्महे अत्युपुत्राय धीमहि तन्नो दत्तात्रेय प्रचोदयात्। ओम गणानां त्वा गणपतिं मवामहे कविं कवीनामुपस्तवस्तव ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नो दिवेधीतसादन श्रीमहागणाधिपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। श्रीमहाननं भूतगणाधिदेवितं कवितसम्भकवितारपश्यतं उपासुतं शोक विनाशकारणं नमामि विघ्नेश्वरः पादमणयम्। ओम श्री महागणाधिपते नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पादारविन्द्योः पाद्यं वाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि वस्त्रं समर्पयामि वस्त्रान्ताभरणान्तान् समर्पयामि उपवेतान् समर्पयामि अधः पुष्पाणि पूजयामि। ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकन्निकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम हेरंबाय नमः ओम लंबपूर्वजाय नमः ओम गजानाय नमः ओम द्वैमधुराय नमः ओम द्विमुखाय नमः ओम सुमुखाय नमः ओम प्रमुखाय नमः ओम सुप्रदीपाय नमः ओम सुखनिधे नमः ओम हेरंबाय नमः ओम लंबपूर्वजाय नमः ओम मान्याय नमः ओम महाबलाय नमः ओम पार्वती प्रेनंदनाय नमः ओम गंगासुते नमः ओम शिवपुत्राय नमः ओम महादेवाय नमः ओम वक्रतुंडाय नमः ओम एकदंताय नमः ओम ताम्रगंधाय नमः ओम पार्वती प्रेनंदनाय नमः श्री महागणाधिपतये नमः। नानाविध परिमल मंत्र पुष्पमालिकां समर्पयामि। ओम उमाये नमः ओम शिवाये नमः महेश्वराये नमः सांबवे नमः ओम पिनाकिने नमः ओम शशिशेखराय नमः ओम माया विभंजनाय नमः ओम मायाकृते नमः ओम नीलकंठाय नमः ओम मृत्युंजयाय नमः सर्वेश्वराय नमः ओम सदाशिवाय नमः श्रीमन्महादेवाय नमः ओम त्रिनेत्रणी नमः ओम शिवप्रियाय नमः उग्राय नमः ओम भूतपतये नमः ओम स्तनये नमः ओम अहिगर्भाय नमः दिगंबराय नमः ओम अष्टमूर्तये नमः अनेकात्मने नमः ओम सहस्रपदये नमः ओम सहस्राक्षाय नमः ओम सधधर्मणे नमः ओम क्षेत्राय नमः ओम दात्राय नमः सुदात्राय नमः ओम सुधात्राय नमः ओम परमेश्वराय नमः कैलासवासिनी नमः कवचनी नमः कठोराय नमः त्रिपुरान्तकाराय नमः ऋषक्काय नमः ऋषभरूढाय नमः सामप्रियाय नमः सर्वमयाय नमः विश्वेश्वराय नमः वीरभद्राय नमः ओम गणानादाय नमः स्वयंभुवे नमः भुवनेश्वराय नमः
कालाये नमः कालाग्निरुद्राये नमः नीलकण्ठाये नमः मृत्युञ्जयाये नमः सर्वेश्वराये नमः सदाशिवाये नमः श्रीमन् महादेवाय नमः ओम उमाये नमः ओम सम्मोगिनी नमः देव्ये नमः सौंदर्य दारिणी नमः एकाक्षरी नमः एकनायकी नमः एकरूपी नमः रूप्ये नमः स्थूलसूच्यपराञ्जे नमः बृन्दुस्वरूपिणी नमः सर्विन्नी नमः शङ्करामजयनायकी नमः मनोर्मणी नमः पराशक्ति नमः योगिन्नी नमः पापनाशभयङ्करी नमः वैष्णार्ये नमः सर्वमङ्गलायै नमः भक्तिप्रियायै नमः गौरी नमः पुरांगिनी नमः पुण्यरूपायै नमः सुभद्री नमः षोडमोक्षस्वरूपिणी नमः रुद्रांगिनी नमः रुद्रांगिनी नमः पार्वती देवी नमः शंकराधीश्वरी नमः नारायणी नमः श्रीमालक्ष्मी नमः देवी नमः सुमंगल्ये नमः दिग्बंधनी नमः भुवनेश्वरी नमः कालिका परमेश्वरी नमः दंडमारणी नमः तुमारणी नमः करुमारणी नमः यल्लदेवताये नमः श्री नमः भारती नमः भद्राये नमः सर्वाण्ये नमः विजयाये नमः स्वयाये नमः स्वाम सर्वगदाये नमः गग्गेन भाराख्ये नमः कमलप्रियाये नमः सरस्वत्ये नमः कमलाये नमः मायाये नमः तांगे नमः वर्णाये नमः जाये नमः शाकंबर्ये नमः शिवाये नमः चंडी नमः कुंडल्ये नमः क्रियाये नमः इंद्रे नमः मध्ये नमः गिरिजाये नमः शुभकाये नमः अंबिकाये नमः ताराये नमः पद्मावती नमः हंसाये नमः उमा महेश्वर स्वामी देवताभ्यो नमः नानाविध परिमल मंत्र पुष्पमालिकां समर्पयामि। ओम आं ह्रीं ह्रूं हैं क्लीं स्वं श्रीं घ्रं ध्रं ओम नमो भगवते श्री दत्तात्रेय स्वामिनी नमः नानाविध परिमल मंत्र पुष्पमालिकां समर्पयामि। धूपं सुगंधं च मनोहरं कविराज संयुक्तेन धूपोभा माग्रेच्यताः धूपमाग्रापयामि। नमस्ते भगवते देव दत्तात्रेय जगद्ध्रुवोः सर्वभद्राः प्रसन्नमनं गुरुशान्तिं प्रयच्छ मे। गुरुदत्तात्रेय स्वामी देवतायै नमः। अन्मया श्रुतये श्री जानपदाकनासना दिगंबरा नमो नित्यं तुभ्यं मे वरदो भव। श्री गुरुदत्तात्रेय नमः। दत्तात्रेय नमः। भूतपेत पिशाचात् यक्षया स्वन्भिरा मंत्रताः दुरधेवा पलायते दत्तात्रेयाः त्रयं भगदेः। गुरुदत्तात्रेय देवतायै नमः। यक्षते जगद्गुरुं देवदेवं जगद्गुरुं दत्तात्रेयं जगद्गुरुं देवदेवा दत्तात्रेय नमो नमः। गुरु दत्तात्रेय देवतायै नमः। श्यामतिं यक्ते संस्करणो दत्तात्रेयं नमामि मे नेते तत्परं सर्वयोग्यानां दत्तात्रेयं नमो नमः। गुरु दत्तात्रेय नमः। सर्पवृक्ष कदं विष्टं विशिष्टानां शरीरिणां यामिनं शान्तिदत्तं शीघ्रं दत्तात्रेय नमो नमः। गुरु दत्तात्रेय नमः। ओम विविध संकल्प विविध दुष्ट नाशकं जनानि कुद्रवेश दत्तात्रेयं नमाम्यहम्।
गुरुदत्तात्रेये नमो नमः गुरुदत्तात्रेये नमः वैद्य दिक्कृतं मंत्रन्याधि यो प्रयोग अस्य कीर्तितं नाश्यतं देव बहुदं दत्तात्रेय नमो नमः गुरुदत्तात्रेय नमो नमः नानाविध परिमल मंत्र पुष्पमालिकां समर्पयामि ओं भूर्भुवस्वः तच्चवतुर्वरेण्य भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओं भूर्भुवस्वरं तच्चोदुल्येन्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओं प्राणाय स्वाहा पानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा परब्रह्मणे तन्नो महानैवेद्यं नारिकेलं कदलीफलं महानैवेद्यं समर्पयामि गुरुदत्तात्रेय नमः कदलीफलं काश्मीर महानैवेद्यं समर्पयामि आनन्दाः सन्मङ्गल नीराजनं दर्शयामि ओं राजाधिराजाय प्रसंगशाहिनी नमो भयं वैः श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैः श्रवणो ददातु कुबेराय वैष्णवराय महाराजाय नमः तत्पुरुषाय विद्महे माला मंत्र परिचितं नमो भगवते दत्तात्रेय सच्चिदानंद विग्रहाय तुष्यताय नमो नमः गुरुदत्तात्रेय नमो नमः आनन्दाः षण्मङ्गल नीराजनं दर्शयामि नीराजनान्तः नमस्करोमि ओम गुरुदत्तात्रेय नमः तत्पुरुषाय विद्महे महादेवाय अतिपुत्राय धीमहि तन्नो दत्तः प्रचोदयात् ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो दत्तः प्रचोदयात् दत्तात्रेय देवतायै नमः सहस्रशीरुषा पुरुषः सहस्राक्ष सहस्रभात् सबोधिं विश्वतो भृत्वा आत्यादिष्टदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यक्षभव्यं हृदां हृदस्य श्वेशानः यदन्मेनातिरोहति एतावानस्य महिमा अधोऽध्याय गच्छ पुरुषः पादोशेषः भवात्मनः ततो विश्यम्यक्रामते शासनामशसने हविः तस्मात् विराडजायत विराजो आदिपुरुषः स जातो अन्तरिक्षः पश्चात् भूमिमदपुरः यत्पुरुषेण अविशा देवायज्ञं तन्वानाः अपद्मं पुरुषं वशं तं यज्ञं बर्हिषि प्रोक्षण्ये पुरुषं जातमग्रतः तेन देवा अजयन्तः साध्यार्षयक्षये
तस्माद्यज्ञः सर्वउदः सामानि जज्ञरे चन्दागुं जज्ञरे तस्मात् यदस्मा अजावयः यत्पुरुषं व्यददः कविराजकल्पयन्ये मुखं यस्य कौ बाहो आहुरुपादामुक्षयते ब्राह्मणो मुखमासे बाहुराजन्यकृतः ओरोहयदद्वैषः अजातो अजायत चन्द्रमासो जातः चक्षुसूर्यो अजायत मुखा इन्द्रश्चाग्निश्च प्राणाद्वायुरजायत आभ्या आसन्तरिक्षं श्रीशौ समवर्तत ध्यां भूमि सदस्रोत्राते अधालोकाकल्पयन्ने वेदामेतं पुरुषं महान्तम् आदित्यमन्नं नमसस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा अभिदन्ददास्ते दाता पुरस्ताद्यमुदारहार चक्रप्रविद्वान् सस्सधीरः प्रतिदस्रतिस्रः तमेवं हित्वानमृतः इह भवति नान्यपन्था विद्यते यनाय प्रजापतिश्च गर्भे अन्तः अजायमानो बहुधाय जजायते तस्य धीरा परिमानन्ति योनिं मरीचीमां मदरक्षन्तु वेदसः यो देवेभ्यो व्रतपति यो देवानां पुरोहितः पूर्वो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तः देवा अग्रे द्रवद्भवन् यस्मै वो ब्राह्मणो विद्यात् तस्य देवा असन्भते रीचते लक्ष्मी च वत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मनीषाण अहं मनीषाण सर्वं मनीषाण ॐ शान्ति शान्ति शान्तिः ॐ तत्पुरुषाय विद्महे अत्रिपुत्राय धीमहि तन्नो दत्तात्रेय प्रचोदयात् ज्ञेयान्तं प्रजापते स्वाहा नैरुत्यादिशानान्तं ॐ भुः स्वाहा ॐ भुवः स्वाहा ॐ शुभः स्वाहा ॐ भूर्भुवः शुभः स्वाहा प्रजापतये तन्नो नमः गणानां त्वा गणपतिं भवामहे कविं कवीनाम् नवोपस्तवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नो दिवि सेदसादनं श्रीमहागणाधिपते स्वाहा श्रीमहागणाधिपते तन्नो मा ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपस्तवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नो दिवि सेदसादनं श्रीमहागणाधिपते स्वाहा श्रीमहागणाधिपते तन्नो मा ओं गणानां त्वा गणपतिं भवामहे कविं कवीनामुपस्तवस्तवं
ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानं शृण्वन्नोदिवेशेत साधन श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम भो भो गणाधिप दुष्टं धारय धारय दुरितं हन हन पापं वद वद रोगं मद्दय मद्दय आरोग्यं गुरु गुरु ओं ओं गां गां गीं गीं गुं गुं पडु पडु सर्वजनं मे वसमानय वसमानय स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम ओं भो भो गणाधिप दुष्टं धारय धारय दुरितं हन हन पापं वद वद रोगं मद्दय मद्दय आरोग्यं गुरु गुरु ओं ओं गां गां गीं गीं गुं गुं पडु पडु सर्वजनं मे वसमानय वसमानय स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम एकदन्ताय विद्महे मूषिकवाहनाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम एकदन्ताय विद्महे पार्वती प्रेनन्दनाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम एकदन्ताय विद्महे मूषिकवाहनाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम एकदन्ताय विद्महे शिवपुत्राय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम एकदन्ताय विद्महे गणाधीशाय धीमहि तन्नो दन्ति प्रचोदयात् स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम भो भो गणाधिप दुष्टं धारय धारय दुरितं हन हन पापं वद वद रोगं मद्दय मद्दय आरोग्यं गुरु गुरु ओं ओं गां गां गीं गीं गुं गुं बड बड सर्वजनं मे वसमानय वसमानय स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम ओं नमो प्रातपते नमो गणपते नमो प्रबलवते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम नमो प्रातपते नमो गणपते नमस्ते नमो प्रबलवते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम नमो प्रातपते नमो गणपते नमो प्रबलवते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम नमो प्रातपते नमो गणपते नमः प्रबलवते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम ओं भो भो गणाधिप दुष्टं धारय धारय दुरितं हन हन पापं वद वद रोगं मद्दय मद्दय आरोग्यं गुरु गुरु ओं पां गां गां गीं गीं गुं गुं बड बड सर्वजनं मे वसमानय वसमानय स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपते तन्नोम ओं गां गणपते स्वाहा। ओं गां गीं गणपते स्वाहा। ओं गां गीं गौ गणपते स्वाहा। ओं गां गीं गौ गं गणपते स्वाहा। ओं गां गीं गं गं गणपते वरद वरदे सर्वजनं मे वसमानय वसमानय स्वाहा। श्रीमहागणाधिपते स्वाहा। श्रीमहागणाधिपतय इदन्नमः ओम श्री गुरुदत्तात्रेय स्वामी यजमानस्याः संकल्प विधानेन अस्याः देवगोत्रो भविष्याः आट्यो नाम्याः मखा नक्षत्रे सिंहराशो जातायाः मैकेल नाम्याः युजनिया नाम्याः स्य यजमान्यस्याः सह कुटुम्बस्याः गुरुदत्तात्रेयः जपकर्मणे होमाञ्च अद्य करिष्ये। ओम तत्पुरुषाय विद्महे अत्तिपुत्राय धीमहि तन्नो दत्तः प्रचोदयात्। ओम तत्पुरुषाय विद्महे अनसुताय धीमहि तन्नो दत्तः प्रचोदयात् स्वाहा। गुरुदत्तात्रेय स्वाहा। गुरुदत्तात्रेय तन्नो ओं तत्पुरुषाय विद्महे दत्तात्रेयाय धीमहि तन्नो दत्तः प्रचोदयात् स्वाहा। गुरुदत्तात्रेयाय स्वाहा। गुरुदत्तात्रेयाय तन्नो ओं तत्पुरुषाय विद्महे
महान्मनाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे पुण्यपुरुषाय धीमहि तन्नो गुरुदत्तात्रेय प्रचोदयात् स्वाहा श्री गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे देवेशाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा दत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे जगदीशाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे परमात्मनेयाय धीमहि तन्नो गुरुदत्तात्रेय प्रचोदयात् स्वाहा दत्तात्रेयाय स्वाहा दत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे सदानंदाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे जगद्गुरवे धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे नित्यतृप्ताय धीमहि दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे निर्वकाराय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे निर्वकल्पाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे निरंजनाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे गुणात्मिकाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे गुणातीताय धीमहि गुरुदत्तात्रेय प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे ब्रह्म विष्णु शिवात्मिकाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे नानारूपदयाय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे नित्याय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम तत्पुरुषाय विद्महे शांताय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम हम ह्रीं ह्रीं हैं क्लं सौं श्रीं ग्लां ग्रां ओम नमो भगवते दत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम हां ह्रीं हों हैं ह्रं सौं सं ग्लं ग्रं ओम नमो भगवते श्री सच्चिदानंद सद्गुरु दत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम हां ह्रीं ह्रों हैं नमो भगवते श्री गुरु दत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम हां ह्रीं ह्रों श्रीं सौं ग्लं भगवते जगद्गुरु श्री माला मंत्रणे विभूषणाय श्री गुरु दत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय नमः ओम श्री महा
మండలమండలాః మాదిత్యాధి చిరంజీవినేః శ్రీ గురుః దత్తాత్రేయాయ స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం తత్పురుషాయ విద్మహే భక్తిపుత్రాయ ధీమహి తన్నో గురు దత్తాత్రేయ ప్రచోదయాత్ స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం శ్రీ సర్వమంత్రస్వరూపాయ సర్వమంత్రస్వరూపిణి సర్వమంత్రస్వరూపాయ సర్వమంగళరూపిణి నమో మహాసిద్ధి స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. సర్వమంత్రస్వరూపాయ సర్వమంత్రస్వరూపిణి సర్వమంత్రస్వరూపాయ సర్వమంగళస్వరూపిణి ఓం నమో సిద్ధాయ స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం శ్రీ సిద్ధ సంతోషాయ సర్వమంత్రస్వరూపాయ సర్వమంత్రస్వరూపిణి సర్వమంత్రస్వరూపాయ సర్వమంగళస్వరూపిణి నమో శ్రీ దత్తాత్రేయాయ స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం పరమమంత్రాయ పరతంత్రస్వరూపిణి చింది గుహిన్ నివారణాయ వ్యాధిన్ వినాశకాయ దుఃఖం హర దురితం దరిద్ర్య విద్రియ మహాసిద్ధి సంతోషాయ ఓం శ్రీ దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం శ్రీ స్వాహాయై స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం తత్పురుషాయ విద్మహే అత్తిపుత్రాయ ధీమహి తన్నో దత్తాత్రేయ ప్రచోదయాత్ స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో దత్తాత్రేయ ప్రచోదయాత్ స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. యోగి రాజా నమో నమః స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. యోగి రాజాయ దేవాయ దత్తాత్రేయాయ నమో నమః స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం దత్తాత్రేయాయ నమః. దత్తాత్రేయ శివం శాంతం ఇంద్రియ నీలకంఠం దత్తాత్రేయాయ స్వాహా. దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం గురు దత్తాత్రేయాయ నమో భగవతే అత్తిపుత్రాయ. ఓం శ్రీ తత్పురుషాయ విద్మహే అత్తిపుత్రాయ ధీమహి తన్నో గురు దత్తాత్రేయ ప్రచోదయాత్ స్వాహా. గురు దత్తాత్రేయాయ స్వాహ. గురు దత్తాత్రేయాయ నమః. ఓం దిగంబరాయ విద్యహేతతే అవధూతాయ ధీమతే తన్నో దత్త ప్రచోదయాత్ స్వాహా. గురు దత్తాత్రేయాయ స్వాహా. గురు దత్తాత్రేయాయ నమః. ఓం దిగంబరాయ విద్యహే అవధూతాయ ధీమహి తన్నో దత్త ప్రచోదయాత్ స్వాహా. గురు దత్తాత్రేయాయ స్వాహా. గురు దత్తాత్రేయాయ నమః. ఓం దిగంబరాయ విద్యతే అవధూతాయ ధీమహి తన్నో దత్త ప్రచోదయాత్ స్వాహా. గురు దత్తాత్రేయాయ స్వాహా. గురు దత్తాత్రేయాయ నమః. త్వం ఆనందమాయాయ ధ్యానమందిరాయ అనంత ఆత్మనందాయ తం పరమానంద స్వాహా. గురు దత్తాత్రేయాయ స్వాహా. గురు దత్తాత్రేయాయ నమః. సచ్చిదానంద రూపాయ చైతన్య దాత్రాయ ఓం చైతన్య దత్తాత్రేయాయ నమో నమః స్వాహా. చైతన్య దత్తాత్రేయాయ స్వాహా. చైతన్య దత్తాత్రేయాయ నమః. తం భక్తవత్సలాయ భక్త తారకాయ భక్త రక్షకాయ దయాగణాయ భజన ప్రియాయ తం ప్రీతి పావనాయ కరుణాకరాయ భవ
भाव्यहराय गुरुदत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदन्नाम त्वं विश्वात्मकाय तं विश्वधाराय विश्वेशाय विश्वनन्दाय तं विश्वनाटकसूत्रधाराय तमेव केशवाय कश्चित्स्त्वम् अस्थिराय नित्याय नित्यराय श्री गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदन्नाम ओम दिगंबराय विद्महे अवधूताय धीमते तनोरूपाय गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदन्नाम ओम तत्पुरुषाय विद्महे अत्तिपुत्राय गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदन्नाम ओम तत्पुरुषाय विद्महे अत्तिपुत्राय धीमहि गुरु दत्तात्रेय प्रचोदयात् स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः गुरु ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः ओम तत्पुरुषाय विद्महे अत्तिपुत्राय धीमहि तन्नो दत्त प्रचोदयात् स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः सहस्रशीर्षा वृषाद्राक्ष सहस्रवासभूमिन् ईश्वरो भृत्वा अष्टदिष्टत् सांगलज्ञ स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवतो धनिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्याम तदे नमः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः याति शिवतमा शिवं बभूवते धनुः शिवासरभ्याय तमदयानो रुद्रमढया याति रुद्रशिवाः धनघोरा पापकाशिनी स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः यामिषं गिरिसन्तहस्ते प्रिविशस्तमे शिवा गिरितत्राङ्कुरभागं पुरुषं जगते शिवेरवससात्मा गिरिसाक्षापदामसे स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः भवोक्षा धतभक्ता दैवाभिषेकहैकं च सर्वाञ्च यातु धान्यः असभ्यासाम्रारणभृतभग्रोच्च मङ्गलः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः यामिषं गिरिशं तहस्ते भृपशस्तवे शिवा गृहासव्यो सरस्वती नीलग्रीभविलोहितः उतैनं गोपाद्रुसन्दृसन्नदार्यः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः असव्यो वसस्पति नीलग्रीभ हिलोहितहुतैनं गोपाद्रुसन्दृसन्नदार्यः उतैनं विश्वाभूतानि सद्धुष्टाम्रियातिनः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः ओम असभ्यो न्यासो नीलग्रीवाय सहस्राक्षाय मेढसे अदो ह्यस्य सत्त्वानो अन्तेभ्यः करन्नमः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः प्रमुञ्चदन्वरभ्योज्यां याच्यते अस्य इसमः पराता भगवो अपस्तन्दनुस्तकं सहस्राक्षसदे सुधे निशेर्याशिल्यानामका शिवो नः सुमना भव स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः विद्यन्दन कवद्भिनो विशल्योपानवाघुम्बुत अनेसन्नस्रेशव आपुरस्य निसङ्गितिः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः असभ्योस्ताम्रो अरणभुतभ्रोक्ष मङ्गलः ये चैमागं हृत्प्रापितोदिशिस्ना वैशाखं येडयीमहे स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः नमो भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिगुणात्मकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः नमो हिरण्यबाहवे शैनाग्न्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो ऋकेशेभ्यः पशूना पतये नमो नमः स्वाहा गुरु दत्तात्रेयाय स्वाहा गुरु दत्तात्रेयाय इदं नमः गिरिसन्तहस्ते प्रवशस्तवे शिवा गिरिसत्पाकं पुरभं जगति प्रियेण भसदात्मा गिरिसाक्षापदामसि
स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम संजनिधन्तहस्ते प्रवसत्तवे शिवाङ्गुरिधत्रागं पुरुषं जगदशिवे नवससात्वा गिरिसाख्या पदामसि यतानः सर्वमिज्जगतसमणः सते स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम भक्तादैवोऽभिषेकहेयं च सर्वाञ्च यातु धान्यः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेणसे स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम अदो ये दुस्तवारे अस्मिन् देहितं स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय शतकण्ठाय च नमः कपर्दने च युक्तकेशाय च स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम सहमानाय सधन्वने च नमः गिरिजाय च जेविष्ठाय च नमो मेदुष्टमाय च समदे च नमः अस्त्राय च भावनाय च नमः बृहति च वर्षीयते च स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम रुद्राय समृद्धने च नमः अग्र्याय च हजवाय च नमः आजवे च झराय च नमः सेभ्याय च जेभ्याय च नमः भोज्याय च सोर्याय च स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम अपरगुणमानाय च विज्ञते च नमः अक्रिकेभ्यो प्रकृकेभ्यो नमः गक्रिकेभ्यो देवानागं हृदयेभ्यो नमः विच्छिन्नकेभ्यो नमः आविर्नकेभ्यो देवानागं हृदयेभ्यः स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम पुरुषाय विद्महे अत्युपुत्राय धीमहि तन्नो दत्तः प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम ओं तत्पुरुषाय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम ओं तत्पुरुषाय विद्महे अच्युपुत्राय धीमहि तन्नो दत्तः प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम तत्पुरुषाय विद्महे चतुर्मुखाय धीमहि तन्नो दत्तः प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम पुरुषाय विद्महे ब्रह्मा विष्णु शिवात्मिकाय धीमहि तन्नो दत्तः प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम ओं तत्पुरुषाय विद्महे अच्युपुत्राय धीमहि तन्नो दत्तः प्रचोदयात् स्वाहा गुरुदत्तात्रेयाय स्वाहा गुरुदत्तात्रेयाय तन्नोम अस्याः यजमानस्याः अस्याः आट्यो नाम्याः मकानक्षत्रे सिंहरासो जातायाः मैकेल् नाम्याः इजोनिया नाम्याः यजमान्यायाः गुरुदत्तात्रेय महाप्रसादसिद्ध्यर्थेन सर्वकार्यसिद्ध्यर्थेन महाशान्ति गुरुशान्ति होमार्क्यम् अद्य करिष्ये ओं भू स्वाहा ओं भुव स्वाहा ओं सुव स्वाहा ओं भूर्भुव सुव स्वाहा प्रजापतये तन्नोम सूर्यारिष्टेत सम्प्राप्ते सूर्यपूजन जगारे सूर्यध्यानं प्रवक्ष्यामि आत्मवीडोपदान्ते स्वाहा सूर्यनारायणाय स्वाहा सूर्यनारायणाय तन्नोम ओं चन्द्रारिष्टेत सममुत्यन्नच्युतायुर्वरदाम्बो स्वाहा मुत्यन्नच्युतायुर्वदताम्बो स्वाहा मुत्यन्नच्युतायुर्वदतां सुव स्वाहा मुत्यन्नच्युतायुर्वदतां भूर्भुव सुव स्वाहा प्रजापतये तन्नोम ओं चन्द्रारिष्टेत सम्प्राप्ते चन्द्रपूजन जगारे चन्द्रध्यानं प्रवक्ष्यामि मनःपीडोपशान्ते स्वाहा मुत्यन्नच्युतायुर्वदतां भू स्वाहा मुत्यन्नच्युतायुर्वदतां भुव स्वाहा मुत्यन्नच्युतायुर्वदतां सुव स्वाहा मुत्यन्नच्युतायुर्वदतां भूर्भुव सुव स्वाहा चन्द्रग्रहाय तन्नोम ओं कुजारिष्टेत सम्प्राप्ते कुजभोजन जगारे कुजध्यानं प्रवक्ष्यामि रागपीडोपशान्ते स्वाहा मुत्यन्नच्युतायुर्वदतां भू स्वाहा मुत्यन्नच्युतायुर्वदतां भुव स्वाहा मुत्यन्नच्युतायुर्वदतां सुव स्वाहा मुत्यन्नच्युतायुर्वदतां भूर्भुव सुव स्वाहा अंगारकग्रहाय तन्नोम बुधारिष्टेत सम्प्राप्ते बुधभोजन जगारे बुधध्यानं प्रवक्ष्यामि बुद्धिपीडोपशान्ते स्वाहा मुत्यन्नच्युतायुर्वदतां भू स्वाहा मुत्यन्नच्युतायुर्वदतां भुव स्वाहा मुत्यन्नच्युतायुर्वदतां सुव स्वाहा मुत्यन्नच्युतायुर्वदतां भूर्भुव सुव स्वाहा उदग्रहाय तन्नोम ओं बुधारिष्टेत सम्प्राप्ते गुरुपूजन जगारे गुरुध्यानं प्रवक्ष्यामि उत्तरवेडोपदान्ते स्वाहा मुत्यन्नच्युतायुर्वदतां भू स्वाहा मुत्यन्नच्युतायुर्वदतां भू स्वाहा मुत्यन्नच्युतायुर्वदतां सुव स्वाहा मुत्यन्नच्युता
आयुर्वदतां भूर्भुवस्सुवः स्वाहा बृहस्पतिग्रहाय तन्नोमाम् ओम शुक्रारिष्टेत संप्राप्ते शुक्रपूजन जगारे शुक्रध्यानं प्रवक्ष्यामि पत्नीपीडो वदान्ति स्वाहा मुत्तिर्नच्युतायुर्वदतां भो स्वाहा मुत्तिर्नच्युतायुर्वदतां भो स्वाहा मुत्तिर्नच्युतायुर्वदतां सुव स्वाहा मुत्तिर्नच्युतायुर्वदतां भूर्भुवस्सुवः स्वाहा शुक्रग्रहाय तन्नोमाः शनिवारिष्टेत संप्राप्ते शनिपूजन जगारे शनिध्यानं प्रवक्ष्यामि प्राणपीडोपशान्ति स्वाहा मुत्तिर्नच्युतायुर्वदतां भो स्वाहा मुत्तिर्नच्युतायुर्वदतां सुव स्वाहा मुत्तिर्नच्युतायुर्वदतां सुव स्वाहा मुत्तिर्नच्युतायुर्वदतां भूर्भुवस्सुवः स्वाहा शनीश्वरग्रहाय तन्नोमाः राह्वारिष्टेत संप्राप्ते राहुपूजन जगारे राहुध्यानं प्रवक्ष्यामि चक्षुपीडोपशान्ति स्वाहा मुत्तिर्नच्युतायुर्वदतां भो स्वाहा मुत्तिर्नच्युतायुर्वदतां भो स्वाहा मुत्तिर्नच्युतायुर्वदतां सुव स्वाहा मुत्तिर्नच्युतायुर्वदतां भूर्भुवस्सुवः स्वाहा राहुग्रहाय तन्नोमाः केत्वारिष्टेत संप्राप्ते केतुपूजन जगारे केतुध्यानं प्रवक्ष्यामि ज्ञानपीडोपशान्ति स्वाहा मुत्तिर्नच्युतायुर्वदतां भू स्वाहा मुत्तिर्नच्युतायुर्वदतां भो स्वाहा मुत्तिर्नच्युतायुर्वदतां सुव स्वाहा मुत्तिर्नच्युतायुर्वदतां भूर्भुवस्सुवः स्वाहा केतुग्रहाय तन्नोमाः आदित्याय सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यस्य राहवे केतवे नमो नमः स्वाहा आदित्यादि नवग्रह देवताय स्वाहा आदित्यादि नवग्रह देवताय निक्षत्रे सिंहराशो जातस्य आट्यो नाम्याः मुत्योत्पालयमालय योगान् मोदय मोदयायुर्वदनवद्य दीर्घायुष्मन्तं गुरो सहजौर्वारकवे वन्दनात् मृत्योर्मुक्षीजमामृत स्वाहा अमृतमुत्तिञ्जयाय तन्नोमाः त्र्यम्बकं यजामहे सुगंधिं पुष्टिमर्दनवं सिंचः मका नक्षत्रे सिंहराशो जाताय आट्यो नाम्याः सेजमान्याय मुत्योत्पालयमालय योगान् मोदय मोदयायुर्वदनवद्य दीर्घायुष्मन्तं गुरो सहजौर्वारकवे वन्दनात् मृत्योर्मुक्षीजमामृत स्वाहा अमृतमुत्तिञ्जयाय तन्नोमाः त्र्यम्बकं यजामहे सुगंधिं पुष्टिमर्दनवं सिंचः मैकेल नाम्याः स्याः मुत्योत्पालयमालय योगान् मोदय मोदयायुर्वदनवद्य दीर्घायुष्मन्तं गुरो सहजौर्वारकवे वन्दनात् मृत्योर्मुक्षीजमामृत स्वाहा अमृतमुत्तिञ्जयाय तन्नोमाः त्र्यम्बकं यजामहे सुगंधिं पुष्टिमर्दनवं सिंचः मैकेल नामदेस्य मुत्योर्पालय योगान् मोदय मोदयायुर्वदनवद्य दीर्घायुष्मन्तं गुरो सहजौर्वारकवे वन्दनात् मृत्योर्मुक्षीजमामृत स्वाहा अमृतमुत्तिञ्जयाय तन्नोमाः त्र्यम्बकं यजामहे सुगंधिं पुष्टिमर्दनवं सिंचः नाम्याः स्याः मुत्योत्पालयमालय योगान् मोदय मोदयायुर्वदनवद्य दीर्घायुष्मन्तं गुरो सहजौर्वारकवे वन्दनात् मृत्योर्मुक्षीजमामृत स्वाहा अमृतमुत्तिञ्जयाय तन्नोमाः त्र्यम्बकं यजामहे सुगंधिं पुष्टिमर्दनवं सिंचः पुष्टिवर्धनं पूर्वारिकमे वन्दना मुक्त्योर्मुक्षीमामृत स्वाहा अमृतमृत्युञ्जयाय तन्नोमाः त्र्यम्बकं यजामहे सुगंधिं पुष्टिवर्धनं भूर्वारिकमे वन्दना मुक्त्योर्मुक्षीमामृत स्वाहा अमृतमुत्तिञ्जयाय तन्नोमाः ओम भू स्वाहा ओम भुवः स्वाहा ओम सुवः स्वाहा ओम भूर्भुवस्सुवः स्वाहा प्रजापतये तन्नोमाः ओम इंद्राय स्वाहा इंद्राय तन्नोमाः अग्नये स्वाहा अग्नये तन्नोमाः यमाय स्वाहा यमाय तन्नोमाः नैऋत्ये तन्नोमाः वरुणाय स्वाहा वरुणाय तन्नोमाः वायुवे तन्नोमाः कुबेराय तन्नोमाः ईशानाय तन्नोमाः यज्ञपुरुषाय तन्नमः ओम पूर्णाहुति देवताभ्यो ओम केशवादि होमं करिष्ये केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय स्वाहा विष्णवे स्वाहा मधुसूदनाय स्वाहा त्रिविक्रमाय स्वाहा वामनाय स्वाहा सेतराय स्वाहा ऋषिकेशाय स्वाहा पद्मनाभाय स्वाहा दामोदराय स्वाहा सर्वं श्रीकृष्णये स्वाहा श्रीकृष्णाय परमात्मने नमः ओम पूर्णाहुति उत्तमान् जोहोति सर्वं भै पूर्णाहुति अस्यमेवावशिष्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते शान्ता समे शान्ता वजकं समेतान्तरिक्षकं शान्तं तद्वायिना शान्तं तन्वे शान्तं वजकं समेतो जौ शान्ता सादित्येन शान्ता सामे शान्ता वजकं समेतो पृथिवी शान्तिः अंतरिक्षकं शान्तिः अवान्तर शान्ति नक्षत्राणि शान्ति आपः शान्ति वनस्पति शान्ति रौद्र शान्ति पुरुष शान्ति ब्रह्म शान्ति ब्राह्मण शान्ति तत्ब्राह्मण शान्ति शान्तिरेव शान्तर्थे अस्तु शान्तिः गोविन्द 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 गोविन्द
स्वामी देवतायै स्वाहा गुरु दत्तात्रेय देवताय इदन्नमः शिवचरणै प्रवर्तयानुषेय प्रवराम्बिका भारद्वाजगोत्रो वैशापस्तम्भशोत्रः आनन्दशर्मणः अस्मितो अभिवादये पुष्पवान् प्रजावान् पशुवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतना आयतनवान् भवति अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतना आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा अपामायतना आयतनवान् भवति चन्द्रमसमायतनं वेद आयतनवान् भवति आपो वा चन्द्रमसमायतना आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतना आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वा पर्जन्यस्यायतना आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतना आयतनवान् भवति नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वा नक्षत्राणामायतना आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतना आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आभावा संवत्सरस्यायतना आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति योऽप्यनागं प्रतिष्ठितां वेद प्रत्येक प्रतिष्ठति राजाधिराजाय प्रसङ्गसाहिनी नमो भयं वैः श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै सवनो ददातु कुबेराय वैष्णवराय महाराजाय ते नमः ॐ राजाधिराजाय प्रसङ्गसाहिनी नमो वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु गुरु दत्तात्रेय स्वामी के जय गुरु दत्तात्रेय स्वामी के जय गुरु दत्तात्रेय स्वामी के जय ओम शतमानं भवति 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 शतायुः पुरुषः ससेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति रोजनो रोजमानः शोभनो शोभमान कल्याणः गुरुदत्तात्रेय स्वामी देवता गुरुबड़ा चपल सिद्धिरस्तु अनेक कार्य अनेक व्यापार अभिवृद्धिरस्तु दीर्घायुष्मान् भव।